Good morning, everyone. We will begin the chanting of Sri Vishnu Sahasranamam with the Dhyana Shlokas. Om Shuklambaradharan Vishnum Shashivarnan Chaturbhujam Prasannavadanan Dhyayet Sarva Vighnopashantaye Narayanan Namaskritya Naran Chaiva Narottamam Devim Saraswatim Vyasam Tato Jayamudirayet Vyasam Vasishthanaptaram Shaktev Pautramakalmasham Parasharatmajam Vande Shukatatam Taponidhim Vyasaya Vishnu Rupaya Vyasa Rupaya Vishnave Namo Vai Brahma Nidhaye Vasisthaya Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane Sadaika Rupa Rupaya Vishnave Sarvajishnave Yasya Smarana Matrena Janma Samsara Bandhanat Vimuchyate Namastasmai Vishnave Prabhavishnave Om Namo Vishnave Prabhavishnave Shri Vaishampayana Uvacha Shrutva Dharmana Sheshena Pavanani Cha Sarvashaha Yudhishthira Shantanavam Punarevabhya Bhashata Shri Yudhishthira Uvacha Kimekam Daivatan Loke Kimbapekam Parayanam Stuvantakam Kamachantaha Prapnuyurmanava Shubham To Dharma Sarva Dharmanam Bhavatah Paramo Mataha Kim Japan Muchyate Jantuhu Janma Samsara Bandhanat Shri Bhishma Uvacha Jagat Prabhum Deva Devam Anantam Purushottamam Stuvannama Sahasrena Purusha Satatothitaha Tameva Charchayan Nityam Bhaktya Purusham Avyayam Dhyayan Stuvannamasyamscha Yajamanastamevacha Anadinidhanam Vishnum Sarvalokamaheshwaram Lokadhyaksham Stuvannityam Sarvadukkadigo Bhavet Brahmanyam Sarvadharmajnam Lokanam Kirtivabdhanam Lokanatham Mahadbhutam Sarvabhutabhavodbhavam Yesha me Sarvadharmanam Dharmodhikatamo Mataha Yadbhaktya Pundarikaksham Savairacche Narasada Paramam Yo Mahattejah Paramam Yo Mahattapaha Paramam Yo Mahadbrahma Paramam Yah Parayanam Pavitranam Pavitram Yah Mangalanam Cha Mangalam Daivatam Daivatanam Cha Bhutanam Yo Vyayah Pita Yatah Sarvani Bhutani Bhavantyadi Yugagame Yasmimscha Pralayam Yanti Punareva Yugakshaye Tasya Loka Pradhanasya Jagannathasya Bhupate Vishnu Nama Sahasram Me Shunu Papa Bhayapaham Yani Namani Gaunani Vikhyatani Mahatmanaha Rishibhih Parigitani Tani Vakshyami Bhutaye Rishirnamnam Sahasrasya Vedavyaso Mahamunihi Chando Nushtup Tatha Devaha Bhagavan Devaki Sutaha Amritamshudbhavo Bhanuhu Amritamshudbhavo Bijam Shaktir Devakinandanaha Trisamahridayam Tasya Shantyarthe Viniyujyate Vishnum Vishnum Mahavishnum Prabha Vishnum Maheshwaram Anekarupa Daityantam Namami Purushottamam Om Asya Shri Vishnu Divya Sahasranama Stotra Mahamantrasya Shri Vedavyaso Bhagavan Rishihi Anushtup Chandaha Shri Mahavishnu Paramatma Shriman Narayano Devata Amritamshudbhavo Bhanuruti Bijam Devaki Nandana Srashteti Shaktihi Udbhavah Kshobhano Devayiti Paramo Mantraha Shankhabhrinnandaki Chakriti Kilakam Shangdhanvagadadhara Ityastram Tathangapani Rakshobhya Iti Netram Trisama Samagasami Iti Kavacham Anandam Parabrahmeti Yonihi Ritusudarshana Kala Iti Digbandhaha Shri Vishwarupa Iti Dhyanam Shri Mahavishnu Prityarthe Sahasranama Jape Viniyogaha Atha Dhyanam Kshirodanvat-pradeshe Shuchimani Vilasat Saikate Mauktikanam Mala Kliptasanastha Sphatika Manini Bhair Mauktika Shubhrairabhrairadabrhairupari Virachita Mukta Varshaihi Anandina Punyadari Nalinagada Shankha Panir Mukundaha Bhuvpadav Yasya Nabhirviyadasura Nilaschandra Suryaucha Netre Karnavashashraudyaur Mukhamapidahano Yasya Vasteyamabdhihi Antastham Yasya Vishwam Suranara Kaha Gobhogi Gandharva Daityaihi Chitram Ram Ram Yate Tam Tribhuvanavapusham Vishnumisham Namami Om Namo Bhagavate Vasudevaya Shantakaram Bhujagasayanam Padmanabham Suresham. विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिगृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भुभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। शशङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदश्यामम् आयताक्षबलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नीता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राय शाश्वतकृष्णः लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो माधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः विशाखपिरमीयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदविक्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंश चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघ शुचिरुजितः अतीन्द्रसङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देशे वपुः श्रीमान् अमेयात्मा महाद्रिधृक् महेश्वासो महीभर्ता श्रीनिवासः सतांगतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तमो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतिः साधुः जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृत्शुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः विशाही विषभो विष्णुः विषपर्वा विशोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशिबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामप्रद प्रभुः युगादिकृत् युगावर्तः नैकमायुमहाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितरन्तजित् इष्टो विशिष्ट शिष्टेष्टः शिखण्डिनवशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्राथीतः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरिजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महद्भिर्वृद्धो वृद्धात्मा महाक्षगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवासमितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानगो ध्रुवः परद्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदप्रणवपृतुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनकालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्टो भूः धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री शमः क्षमः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुकृत् मनोहरोजितक्रोधः वीरबाहुर्विदारणः स्वापनसोषो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सतसत्सर्वक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुचित्पुरुषोत्तमः विनयोजय सत्यसन्धः दाशार्हः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयन्तकः अजो महार्हः स्वाभाव्यः जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्य दशाध्यक्षः महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः वेधास्वाङ्गोचितकृष्णः दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमशान्तः निष्ठा शान्तिः परायणं शुभाङ्गशान्तिदर्शष्टा कुमुदकोलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमताम्बरः श्रीदशीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेयः श्रीमाल्लोकत्रयाश्रयः सक्षसङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्ण सर्वतश्चक्षुः अनीश शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवकेशिहा हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुः वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः। महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपुरयिता पुण्यः पुण्यकीर्तिरनामयाः मनोजवस्थितकरः वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्यामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोथापराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकः यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्द्राङ्गदी वीरः विषमशून्यः घृताशिरचलच्चलः अमानीमानुदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधयो धन्यः सत्यमेधाधराधरः तेजो वृषो दुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवद्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदः रत्ननाभसुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाकृतो महागतः महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यपावनो निलः अमृतांशो मृतवपुः सर्वज्ञ सर्वतो मुखः सुलभः सुवृतसिद्धः चतुर्जिच्छत्रुतापनः न्यग्रोधो स्वतः चानूरान्ध्रनिषूदनः सहस्राक्षि सप्तजिह्वः सप्तैधः सप्तवाहनः अमूर्तिरनघोचिन्त्यः भयकृद्भयनाशनः आनुबृहत्कृशस्थूलः गुणभृन्निर्गुणो महान् आधृतस्वाधृतस्वास्यः प्राग्वंशोंशवर्धनः भारभृत्काथीतो योगी योगीश सर्वकामदः आशमशमनः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदः दण्डो दमितादमः अपराजितः सर्वसहः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो व्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिल कपिलव्ययः स्वस्ति स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रम योजित शासनः शब्दातिक शब्दसहः शिशिर शर्वरीकरः अक्रूरः पेशरो दक्षः दक्षिणः क्षमिनाम्बरः बिद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीः जितमन्योद्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन जन्मादिः भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणद प्रणवपणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भुर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नम् अन्नादयेव च आत्मयोनिः स्वयं जातः वैखानः सामगायनः देवकीनन्दनस्रष्टा कृतीशपापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुः वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुः वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुः वासुदेवोऽभिरक्षतु। श्री वासुदेवोऽभिरक्षतु ॐ नमः इति। फलश्रुति श्री भीष्म उवाच विधीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं ययिदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात्, क्षत्रियो विजयी भवेत्, वैश्यो धनसमृद्धः स्यात्, शूद्रः सुखमवाप्नुयात्, धर्मार्थी प्राप्नुयात् धर्मम्, अर्थार्थी चार्थमाप्नुयात्, कामानवाप्नुयात् कामी, प्रजार्थी चाप्नुयात् प्रजाम्, भक्तिमान् यस्य दोत्थाय शुचिस्तद्गतमानसः, सहस्रं वासुदेवस्य नाम्नां एतत् प्रकीर्तयेत्, यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च, अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्, न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति, भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः, रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्, भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः, दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमं सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः, वासुदेवाश्रयो मत्यः वासुदेवपरायणः, सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं, न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित्, जन्म मृत्यु जरा व्याधि भयं नैवोपजायते, इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः। युज्येतात्मसुख शान्ति श्रीधृति स्मृति कीर्तिभिः, न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः, भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे, द्यौसचन्द्रार्क नक्षत्रा खं दिशो भूर्महोदधिः, वासुदेवस्य वीर्येण विधृतानि महात्मनः, ससुरासुरगन्धर्वं सयोक्षरगराक्षसं, जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्, इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः, वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च, सर्वागमानामाचारः प्रथमं परिकल्पते, आचार प्रभवो धर्मः धर्मस्य प्रभुरच्युतः, ऋषयः पितरो देवा महाभूतानि धातवः, जंगमाजंगमं चेदं जगन्नारायणोद्भवं, योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च, वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्, एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः, त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुक् अव्ययः, इमं स्तवं भगवतः विष्णोर्व्यासेन कीर्तितं, पठ्येते इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च, विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं, भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं, न ते यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच, पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम, भक्तानामनुरक्तानां त्राता भव जनार्दन। श्री भगवान् उवाच, यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव, सोऽहं एकेन श्लोकेन स्तुत एव न संशयः, स्तुत एव न संशय। ॐ नमः इति। व्यास उवाच, वासनाद् वासुदेवस्य वासितं भुवनत्रयं, सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते, श्री वासुदेव नमोऽस्तु ते। ॐ नमः इति। पार्वत्युवाच, केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच, श्रीराम राम रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने, श्रीराम राम रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने, श्रीराम राम रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने, श्रीराम नाम वरानन। ॐ नमः इति। ब्रह्मोवाच, नमोऽस्त्वनन्ताय सहस्रमूर्तये, सहस्रपादाक्षिशिरोरुबाहवे, सहस्रनाम्ने पुरुषाय शाश्वते, सहस्रकोटिवधारिणे नमः, सहस्रकोटिवधारिणे। ॐ नमः इति। सञ्जय उवाच, यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः, तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम। श्री भगवानुवाच, अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते, तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां, धर्म संस्थापनार्थाय संभवामि युगे युगे। आर्ता विषण्णा शिथिलाश्च भीताः, घोरेषु च व्याधिषु वर्तमानाः, संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखाः सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकटी स्वभावात्, करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। इति श्री विष्णु दिव्य सहस्रनाम स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। We now proceed to Kolaru Padhigam. வேயுறு தோழி பங்கன் விடமுண்ட கண்டன் மிக நல்ல வீணை தடவி மாசரு திங்கள் கங்கை முடிமேலணிந்து என் உளமே புகுந்த அதனால் ஞாயிறு திங்கள் செவ்வாய் புதன் வியாழன் வெள்ளி சனி பாம்பிரண்டும் உடனே ஆசரு நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே எம்பொடு கொம்பொடாமை இவை மார்பிலங்க எருதேறி ஏழையுடனே ஒன்பது மத்த மாலை புனல் சூடி வந்து என் உளமே புகுந்த அதனால் ஒன்பதொடு ஒன்றோடு 7 18 6 முடனாய நாள்கள் அவைதாம் அன்போடு நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே ஒருவள பவள மேனி ஒளி நீரணிந்து உமையோடு வெள்ளை விடைமேல் முருகலர் கொன்றை திங்கள் முடிமேலணிந்து என் உளமே புகுந்த அதனால் பெருமகள் கலைய தூர்த்தி செயமாது பூமி திசை தெய்வமான பலவும் அறநெறி நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே மதிநுதல் மங்கையோடு வடபாலிருந்து மறையோதும் எங்கள் பரமன் நதியோடு கொன்றை மாலை முடிமேலணிந்து என் உளமே புகுந்த அதனால் பொதியுரு கால நங்கி நமனோடு தூதர் கொடுநோய்களான பலவும் அதிகுணம் நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே நஞ்சனி கண்டன் எந்தை மடவாழ்த்தனோடும் விடையேறும் நங்கள் பரமன் துஞ்சுருள் வன்னி கொன்றை முடிமேலணிந்து என் உளமே புகுந்த அதனால் வெஞ்சினாவுனரோடும் உருமிடியும் இன்னும் மிகையான பூதம் அவையும் அஞ்சிடும் நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே வாழ்வரி அதலதாடை வரி கோவணத்தர் மடவாழ்த்தனோடும் உடனாய் நான் மலர் வன்னி கொன்றை நதி சூடி வந்து என் உளமே புகுந்த அதனால் கோளரி உழுவையோடு கொலையானை கேளல் கொடுநாகமோடு கரடி ஆளரி நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே செப்பில முளைனின் மங்கை ஒரு பாகமாக விடையேறு செல்வன் அடைவான் ஒப்பிளமதியும் அப்பும் முடிமேலணிந்து என் உளமே புகுந்த அதனால் வெப்பொடு குளிரும் வாதம் மிகையான பித்தும் வினையான வந்து நலியா அப்படி நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே வேள்பட விழி செய்தன்று விடைமேலிருந்து மடவாழ்தனோடும் உடனாய் வான்மதி வன்னி கொன்றை மலர் சூடி வந்து என் உளமே புகுந்த அதனால் ஏழ்கடல் சூடி லங்கை அரையந்தனோடும் இடரான வந்து நலியா ஆழ்கடல் நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே பல பல வேடமாகும் பரநாரி பாகன் பசுவேறும் எங்கள் பரமன் சலமகளோடு பெருக்கு முடிமேலணிந்து என் உளமே புகுந்த அதனால் மலர் மிசையோனுமாலும் மறையோடு தேவர் வருகாலமான பலவும் அலைகடல் மேறு நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே கொத்தளர் குழலியோடு விசையர்கு நல்கு குணமாய் வேட விகிர்தன் மத்தமும் மதியும் நாகம் முடிமேலணிந்து என் உளமே புகுந்த அதனால் புத்தரோடு அமனைவாதில் அழிவிக்கும் அண்ணல் திருநீறு செம்மை திடமே அத்தகு நல்ல நல்ல அவை நல்ல நல்ல அடியாரவர்க்கு மிகவே தேனமர் பொழில் கொள்ளாலை விளை சென்னல் துண்ணி வள செம்பொன் எங்கும் நிகழ நான் முகநாதியாய பிரமாபுரத்து மறைஞான ஞான முனிவன் தான் ஒரு கோளும் நாளும் அடியாரை வந்து நலியாத வண்ணம் உரை செய் ஆனு சொல் மாலையோதும் அடியார்கள் வானில் அரசாழ்வர் ஆணை நமதே. ஓம் நமோ நாராயணா, ஓம் நம சிவாயா. Thank you. Thank you, sir.